श्री भ्रभराम भासमेत मल्लिकार्जुन स्वामी वारी नित्य पूजा कैंकर्यंलो भागंगा ई समयमुन पुष्पार्चन तदनंतरम पावलिंपु सेवा कार्यक्रम एकांत सेवा कार्यक्रम का जरुपुकोबोतुन्नामु कावुन भक्त महाशयुलेल्लरू कूडा भक्ति श्रद्धलतो स्वामी अम्मवारी पूजा कैंकर्यानि वीक्षिंचि स्वामी अम्मवारी संपूर्ण कृपा आशीस्सुलु पोंदगलरु। ओं नमः शिवाय। श्री गणेश शारदा गुरुभ्यो नमः। हरः ओम। शिवो नाम रूपाभ्यां या देवी सर्वमंगला तयो संस्मरणात् पुंसां सर्वतो जयमंगलम्। शुक्लां भरदरं विष्णुं शिशुवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। देवीं वाजमदनयन्त देवाहदां विश्वरूपा प्रभो वदन्ते सानो मन्त्रेजमूर्जं दुहाना धेनुर्वार्गस्मानुपतिष्ठतैतो अयं मुहूर्त शुभमुहूर्तो अस्तु। ओं हृद्यास्म हव्यै नमसो वसध्या मित्रं देवं मित्रतेजं नो अस्तु। अनुराधान हविषा वर्धयन्तः शतं जीवेम जलधस्स वीराः। उत्तरोत्तराभिवृद्धिरस्तु आचम्या हस्तं प्रक्षाल्या। ओं नमः शंभवे तमयो भवे च स्वाहा। नमः शंकराय तमयस्कराय च स्वाहा। नमः शिवाय च शिवतराय च स्वाहा। अप उपस्पृश्य उत्तिष्ठन्तु भूतपिशाचाः सर्वे ते भूमिवारकाः एते शापविरोधेन ब्रह्म कर्म समारभेत। ॐ भोः ॐ भवः भुगुं स्वः ॐ महः भुं जनः भुं तपः भुगुं सत्यमं दत्तमितरपरे अन्यं भृगो देवस्य धीमहि धियो यो न प्रचोदयात्। मापो ज्योतिरसोऽमृतं ब्रह्म भूद्भवः सुवरो। आगमार्तन्तु देवानां गमनार्तन्तु रक्षसाम् कुर्वे घण्टारवं भक्त्या देवताः क्वारलाञ्चनम्। घण्टानादं कृत्वा कुसुमाक्षतान् गृहीत्वा मम उपात्त समस्त दुरितक्षेद्भारा गंगा पार्वती भ्रमरांभासमेत मल्लिकार्जुन महास्वामी देवतामुद्दिश्य भ्रमरांभासमेत मल्लिकार्जुन महास्वामी देवता प्रीत्यर्थम् ओं शिव शिव शंभोराज्ञेय प्रवर्तमानस्य आद्य ब्रह्मणः द्वितीय परार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्भीपे भरतवर्षे भरतखण्डे मेरोह दक्षिणदिग्भागे कृष्णा कावेर्योर मध्य प्रदेशे श्रीशैल महाक्षेत्रे भ्रमरांभा समेत मल्लिकार्जुन महास्वामी देवता सन्निधो अस्मिन् वर्तमान व्यवहार गजान्द्रमाने शालिवाहन शके प्रभवादि षष्ठ संवत्सरा नामज्ये स्वस्ति श्री शुभकृत राम संवत्सरे उत्तराजरे शिशिरऋतो माघमासे कृष्णपक्षे चिबिति शुभदितो शुभवासर युक्तायां भौमवासरयुक्तायां रात्रिकाले शुभनक्षत्रे शुभयोगे शुभकरणे एवङ्गुणमशेषणमशिष्टायाम् अस्यां वर्तमानायां शुभदितौ लोककल्याणार्थं सर्वेषां भक्तजनानां सम्पूर्ण आरोग्य आयुष्याभिवृद्ध्यर्थं देशसुभिक्षताबलसिद्ध्यर्थं श्रीशैलक्षेत्राभिवृद्ध्यर्थं श्री भ्रमरांभासमेत मल्लिकार्जुन महास्वामी देवता नित्योत्सवाख्ये कर्मणि कल्याण महोत्सव अनंतर पुष्पोत्सव सेनोत्सव पूजाच करिष्येत संकल्प्या कुसुमाक्षतान् शुद्धोदक पात्रे निक्षिप्य हस्तमाचाद्या कलशं गन्धपुष्पाक्षतैरभ्यश्च कलशस्योपरि हस्तं निधाय। ॐ गंगे च मने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। इति कलशी रुद्राद देवता आवाश्चाष्टविधोपचारैः सम्पूज्या तेनोदकेन पूजा द्रव्याणि देवम् आत्मानञ्च सम्प्रोक्षा श्रीमहागणाधिपति पूजाञ्च करिष्ये। ओं गणानान्त्वा गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तवं ज्येष्ठराज्यं ब्रह्मणां ब्रह्मणस्पद आनश्रण्वन्नोतिभिस्सेदसादनं श्रीमहागणाधिपतये नमो नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि उपचारिकस्थानं नमो भ्रातपतये नमो गणपतये नमः प्रभतपतये नमस्ते अस्तलं भूतराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। महागणाधिपतये नमो नमः उपचारिकस्थानं समर्पयामि महागणाधिपतये नमो नमः वस्त्रार्थमक्षतानिं समर्पयामि शिवसूत्रार्थम् अक्षतानिं समर्पयामि महागणाधिपतये नमो नमः। दिव्यपरिमलचन्दनं समर्पयामि अलङ्करणार्थम् आभरणार्थम् हरिद्राकुङ्कुमान् समर्पयामि पुष्पैः बिल्वैः पूजयामि। ॐ सुमुखाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ गजकर्णिकाय नमः। ॐ लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्नराजाय नमः। ॐ गणाधिपाय नमः।
ओम धूम्रकेतवे नमः ओम गणाध्यक्षाय नमः ओम पालचंद्राय नमः ओम गजाननाय नमः श्री महागणाधिपतये नमो नमः नानाविध परिमल पत्र पुष्पाणि समर्पयामि वनस्पतिरसो वेदो गंधाध्यो धूपोत्तमः अग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमां ग्रापयामि दीपं दर्शयामि धूपदीपानन्तरं शुद्धादमनीयं समर्पयामि ओम भोद्भवस्वः तत्सवितरवरेण्यं भर्गो देवस्वीमे धियो यो न प्रचोदयादर्दन्त्वा सत्यं प्रसिञ्चामि अमृतमस्तोमृतोपस्रमसि महागणाधिपतये नमो नमावसरार्थं नारिकेलबलनैवेद्यं निवेदयामि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ज्ञानाय स्वाहा ओम दानाय स्वाहा नपानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये पाणयं समर्पयामि हस्तपाद प्रक्षालनं समर्पयामि मुखे शुद्धादमनीयं समर्पयामि मनोन्मना जनमः ताम भूलं समर्पयामि सुवर्ण पुष्पदक्षिणां समर्पयामि कर्पूर मंगलनीराजनम् ओम हिरण्यपात्रम मधो पूर्णम ददाति मदव्यो सारेते एकदा ब्रह्मणमुपहरते एकदैव यमानायस्तेजो ददाति महागणाधिपतये नमो नमः कर्पूर नीराजनम् दर्शयामि अनन्तरम् शुद्धा आचमनीयं समर्पयामि नमः पार्वतीपतये शिव हर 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 महादेव एकदन्ताय विद्महे वक्रदन्ताय धीमहे तन्नो दन्ति प्रचोदयात् महागणाधिपतये नमः तव पादारविन्दयोः सुवर्ण दिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि आत्मप्रदक्षिणनमस्कारान् समर्पयामि अनेन ध्यानावाहनादि यथाशक्ति षोडशोपचार पूजेन भगवान् सर्वात्मकः सर्वं श्री महागणाधिपतिपदा सुप्रीता सुप्रसन्ना वरदा भवतोति साक्षर हिरण्योदकं विसृज्य एतत्फलं श्री विघ्नेश्वरार्पणमस्तो महागणाधिपति प्रसादं यजमानस्य शिरसा गृह्णामि शिरसा गृह्णातो सहस्र परमादेवी शतमूलाशिताङ्कुर सर्वगं हरतु मे पापं दूर्वात् स्वप्ननाशने महागणाधिपति अनुग्रहदा फलसिद्धिरस्तो श्री महागणाधिपतये नमो नमः यथास्थानं प्रवेशयामि पूजा काले पुनरागमनाय च बलो विघ्नेश्वर भगवान् की जय भ्रमराम्बासमेत मल्लिकार्जुन महास्वामिने नमो नमः ध्यानं वन्दे शम्भुमहापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कमह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं भ्रमराम्बासमेत मल्लिकार्जुन महास्वामिने नमो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि शुद्धोदकस्नानं परमानन्दबोधाब्धो निमग्नजमूर्तये साङ्गोपाङ्गमिदं स्नानं कल्पयामि प्रसीद मे उन्मामन्दर्जभो वृत्वान् पक्षीयसावयसानादमानं गृणीवच्छायामरपाशीयाविभाषेयं रुद्रस्य सुम्नं श्रीभ्रमराम्बासमेतमल्लिकार्जुन महास्वामिने नमो नमः शुद्धोदक स्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि भ्रमराम्बासमेतमल्लिकार्जुन महास्वामिने नमो नमः वस्त्रयुग्ममानिं समर्पयामि शिवसूत्रं समर्पयामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृता आतो सुचरभिभूतिं समर्पयामि दिव्यपरिमलचन्दनं समर्पयामि अक्षतानिं समर्पयामि अलङ्करणार्थम् आभरणार्थं हरिद्रासहितकुङ्कुमचूर्णानिं समर्पयामि पुष्पैः पूजयामि ॐ भवाय देवाय नमः ॐ शर्वाय देवाय नमः ॐ ईशानाय देवाय नमः ॐ पशुपतेर्देवाय नमः ॐ रुद्राय देवाय नमः मुग्राय देवाय नमः भीमाय देवाय नमः महतो देवाय नमः भवस्य देवस्य पत्ने नमः शर्वस्य देवस्य पत्ने नमः ईशानस्य देवस्य पत्ने नमः महतो देवस्य पत्ने नमः ओम रुद्रस्य देवस्य पत्ने नमः मुग्रस्य देवस्य पत्ने नमः भीमस्य देवस्य पत्ने नमः महतो देवस्य पत्ने नमः भ्रमराम्बासमेतमल्लिकार्जुन महास्वामिने नमो नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि वनस्पतिरसोपेतो गन्धाढ्यो धूपोत्तमः अग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमां ग्रापयामि दीपं दर्शयामि धूपदीपानन्तरं शुद्धा आचमनीयं समर्पयामि ॐ भोद्भवस्वः तत्सवितरवरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् आरतन्त्वा सत्यं प्रसिञ्चामि अमृतमस्तोमृतोपस्रमसि श्रीभ्रमराम्बासमेतमल्लिकार्जुन महास्वामिने नमो नमावसरार्थं नारिकेलबलजनकरुण महानैवेद्यं निवेदयामि पानीयं समर्पयामि हस्तपाद प्रक्षालनं समर्पयामि मुखे शुद्धाचमनीयं समर्पयामि मनोन्मना जनमः तां भूलं समर्पयामि कर्पूर महामंगल आनंद नीराजनम ओम कर्पूर गौरम कर्णावतारम संसार सारम जगेन्द्रहारम सदा वसंतम हृदयारविंदे भवम भवामी सहितं नमामि।
భ్రమరాంబాసమేత మల్లికార్జున మహాస్వామినే నమో నమః కర్పూర మంగళానంద నీరాజనం దర్శయామి నీరాజనానందరం రుద్ధాదమలియం సమర్పయామి నమః పార్వతీపతయే శివ హర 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 మహాదేవ వ్యోమ వ్యోమాయ విద్మహే సూక్ష్మ సూక్ష్మాయ ధీమహే తన్న శివ ప్రచోదయాత్ కాత్యాయనాయ విద్మహే కన్యకుమారి ధీమహే తన్నో దుర్గి ప్రచోదయాత్ భ్రమరాంబాసమేత మల్లికార్జున మహాస్వామినే నమో నమః తవ పాదారవిందయో సువర్ణ దివ్య మంత్ర పుష్పాంజలిం సమర్పయామి ఆత్మ ప్రదక్ష నమస్కారాన్ సమర్పయామి శన్నో మిత్రస్యం వరుణ శన్నో భవత్వర్యమాం జన్న ఇంద్రో బృహస్పతి జన్నో విష్ణు రుద్రక్రమ నమో బ్రహ్మణే నమస్తే వాయో త్వమేవ ప్రత్యక్షం బ్రహ్మాసి త్వమేవ ప్రత్యక్షం బ్రహ్మ వదిష్యామి ఋతం వదిష్యామి సత్యం వదిష్యామి తన్మా భవతో తద్భక్తార భవతో అవతు మామవతు భక్తారం ఓం శాంతి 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 దేవాదిదేవయో అనంత భోగోస్తు అనయా ధ్యాన పూజా వాహనాది షోడశోపచార పూజేన భగవాన్ సర్వాత్మకః సర్వం శ్రీ భ్రమరాంబాసమేత మల్లికార్జున మహాస్వామి దేవత దివ్య చరణారవిందార్పణమస్తు లోకా సమస్త సుఖినో భవంతు సమస్త సన్మంగళాని భవంతు సర్వేషాం భక్తజనానాం శ్రీ భ్రమరాంబాసమేత మల్లికార్జున మహాస్వామి దేవత ప్రసాదం శిరసా గృహామి శిరసా గృహాతో శతమానం భవతి శతాయు పురుష శతేంద్రియ ఆయుష్యేంద్రియే ప్రతిష్ఠతి భ్రమరాంబాసమేత మల్లికార్జున మహా స్వామిదేవతావర ప్రసాద సిద్ధిరస్తు మనోభీష్టబల సిద్ధిరస్తు సర్వేషాం భక్తజనానాం సంపూర్ణ ఆరోగ్య ఆయుష్యాభివృద్ధిరస్తు దేశ సువిక్షతా ఫల సిద్ధిరస్తు తథాస్తు హస్తీకురంగం గిరిమధ్యరంగం శృంగారితాంగం గిరిజానుసంగం మూర్ధేందుగంగం మదనాందభంగం శ్రీశైలలింగం శిరసా నమామి శ్రీశైలలింగం మనసా స్మరామి హర నమః పార్వతీపతయే శివ హర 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 మహాదేవ.